वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम् स्वस्तिस्त्रि प्लवनाम संवत्सरस्य चैत्र बहुल प्रथमायाः बुधवासरस्य तदनु एकविंशत्युत्तर द्विसहस्रतम वर्षस्य एप्रिल अष्टाविंशतितम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृत भारती तेलंगाना संप्रति वार्ताः श्रूयन्ता प्रवाचकः रामप्रसादः वार्ता संपादकः श्री सामलमोहनः। अद्यतन वार्ताः भारतदेशे करोनायाः प्रभावः अधिकः अस्ति इति ज्ञात्वा साहाय्यं कर्तुं केचन देशाः अग्रे समागताः सन्ति। तेषु आयरलैंड देशः भारताय 700 प्राणवायोः कॉन्सेंट्रेटर्स इतर वैद्य सामग्रीं च अद्य प्रातः संप्रेषयति इति एरिश दूतः ब्रेंडन महोदयः ह्यः सूचितवान्। तथैव ऑस्ट्रेलिया देशः भारताय प्राणवायोः भाण्डानि वैद्य सामग्रीं 100 प्राणवायोः कॉन्सेंट्रेटर्स 3000 वेंटिलेटर्स च प्रदातुं ह्यः निर्णयं स्वीकृतवान्। देहल्याः विवान नाम बालकः शिवतांडव स्तोत्रस्य 15 श्लोकान् केवलं 55 सेकंड्स मध्ये पठित्वा ह्यः इंडिया बुक ऑफ रिकॉर्ड्स मध्ये स्थानं प्राप्य इच्छया पठति चेत् यत्किमपि कष्टं न भवति इति च विवान बालकः निरूपितवान्। जम्मू काश्मीरे गंडरबाल जनपदस्य बाबा वाइल नामनि आदर्शग्रामे गत 30 वर्षेभ्यः एकापि गृहहिंसा घटना नास्ति इति च विशेषः। अस्मिन् ग्रामे विवाह समये वरशुल्कं आभरणानि च उपायन रूपेण प्रदान विषये निषेधं परिकल्प्य धनिकाः सामान्याः च साधारण रूपेण विवाहं समाचर्य व्यये वधूवरयोः बन्धवः समानरूपेण सहभागं स्वीकुर्वन्ति इति। करोनायाः आपत्काले सेवाकरणे अग्रेसराः वैद्याः सेवकाः च स्वप्राणान् अपि अपरिगणय्य अत्युत्तमतया सेवां कुर्वन्ति इति ज्ञात्वा एतेभ्यः सर्वकारीयवैद्येभ्यः सेवकेभ्यः च अग्रे उचितरूपेण विमानप्रयाणार्थम् अवकाशं परिकल्पयिष्यामः इति च विस्तारा संस्था ह्यः प्रकटितवती। आन्ध्रप्रदेशे आगामि मे मासस्य प्रथमदिनाङ्कात् 31तमदिनाङ्कपर्यन्तं दशमकक्षाछात्रेभ्यः ग्रीष्मविरामान् दत्त्वा पूर्वचिन्तनानुगुणं जून् मासस्य 7तमदिनाङ्कात् दशमकक्षापरीक्षाः संचालयिष्यामः इति च विद्याशाखामन्त्री श्रीमान् आदिमूलपु सुरेश महोदयः ह्यः सूचितवान्। तेलंगानायां करोना चिकित्सां आरोग्यश्री परियोजनायां मेलनार्थं शासनसभा सदस्य सीतक्का महोदया दिनद्वयं यावत् निराहार दीक्षां कृतवती। किन्तु तेलंगानायाः आरक्षकाः ह्यः अस्याः दीक्षायाः भंगं कृत्वा सीतक्का महोदयां बद्ध्वा उस्मानिया वैद्यालयं नीतवन्तः। इति वार्ताः। अद्यतनं सुभाषितम्। कर्तव्यमाचरन् सुष्ठु अकर्तव्यमनाचरन् तिष्ठति प्रकृताचारे सवा आर्य इति स्मृतः।
भावः यः स्वकर्तव्यानि उत्तमतया समाचरति अकर्तव्येभ्यः दूरे तिष्ठति यः प्रस्तुताचरणे अग्रे भवति सः एव आर्यः इव लोके कीर्तिं प्राप्नोति इति अस्तु श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः तावत्पर्यन्तं मङ्गलं भवतु धन्यवादाः संस्कृतं वदतु आधुनिकः भवतु।